इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः निरंजन कुमार निर्मलः प्रथमं मुख्य वार्ताः वित्त मन्त्रिणा सीतारमणेन प्रोक्तं यत् प्रशासनं कोविड महामार्याः दुष्प्रभाव कारणात् ऋणानां पुनर्निर्धारणार्थं उद्योगानां अध्यर्थना विषये भारतीय रिजर्व बैंकेन सह सम्भूय कार्यम् आचरति। प्रधानमंत्री अद्य स्मार्ट इंडिया हैकथन कार्यक्रमं संबोधयिष्यति। भारते 10 लक्षतोप्यधिकाः जनाः कोविड संक्रमणात् स्वस्थीभूताः। स्वस्थीभूतानां जनानां मितिः समिध्य भूयोऽपि प्रतिशतं 64 मिता संजाता। प्रशासनेन प्रोक्तं यत् ऐषमः 280 अधिक 800 लक्ष प्रहल परिमितेषु क्षेत्रेषु आषाढ़ीय शस्यानां वपनं विहितमस्ति। अपि च ईद उल अजहा पर्वावसरे राष्ट्रपतिना उपराष्ट्रपतिना च देशवासिभ्यः शुभकामनाः व्याहृताः। वार्ताः विशदीकृत्य वित्तमन्त्रिणा निर्मला सीतारमणेन प्रोक्तं यत् प्रशासनं कोविड महामार्याः दुष्प्रभाव कारणात् ऋणानां पुनर्निर्धारणार्थं उद्योगानां अध्यर्थना विषये भारतीय रिजर्व बैंकेन सह सम्भूय कार्यम् आचरति। वित्तमंत्री गतदिने फिक्की इति भारतीय वाणिज्योद्योग परिसंघस्य राष्ट्रीय कार्यकारी समित्याः उपवेशनं संबोधयति स्म। श्रीमती सीतारमणेन प्रोक्तं यत् बैंकानि आपत ऋण सौविध्यस्य अन्तर्गतं समाविष्टानां सूक्ष्म लघु मध्यमोद्योगेभ्यः ऋणं प्रदातुं निराकर्तुं नैव अर्हिष्यन्ति। अस्य नियमोल्लंघने सति प्रशासनं सूचितव्यम्। वित्तमन्त्रिणा निगदितं यत् स्वास्थ्य निभालनं समेत्य अन्योत्पादेषु वस्तु सेवाकरं न्यूनीकर्तुं वस्तु सेवाकर परिषदा निर्णयः विधास्यते। प्रधानमंत्री अद्य स्मार्ट इंडिया हैकथन कार्यक्रमं संबोधयिष्यति। अवसरेऽस्मिन् श्रीमोदी नूतन राष्ट्रीय शिक्षा नीति विषये स्वकीयं वक्तव्यम् अपि प्रस्तोष्यति। नातिचिरमेव प्रधानमन्त्रिणः अध्यक्षे केन्द्रीय मन्त्रिमण्डलेन 20+ 2000 वर्षीय राष्ट्रीय शिक्षा नीति अनुमोदिता। अनया शिक्षानीत्या विद्यालयीय शिक्षा क्षेत्रे उच्च शिक्षा क्षेत्रे च व्यापक परिष्कारार्थं मार्गः प्रशस्तः जातः। उपराष्ट्रपतिना एम वेंकैया नायडुना प्रोक्तं यत् अभिनव राष्ट्रीय शिक्षा नीत्या सर्वेषु बालेषु युवजनेषु च गुणान्विता शिक्षा प्रापणार्थं महत्वाधायी पदक्षेपोऽयम्। शिक्षा मन्त्रिणा रमेश पोखरियाल निशंकेन प्रोक्तं यत् नूतन राष्ट्रीय शिक्षा नीतिः देशे विद्यालयेषु उच्च शिक्षा क्षेत्रे च महत्परिवर्तनम् आपादितुं मार्गं प्रशस्तं विधास्यति। भारते 10 लक्षतोप्यधिकाः जनाः कोविड संक्रमणात् स्वस्थीभूताः। स्वस्थीभूतानां जनानां मितिः समेध्य भूयोऽपि प्रतिशतं 64 मिता संजाता। केन्द्रीय स्वास्थ्य मन्त्रिणा डॉ हर्षवर्धनेन इयम् उपलब्धिरूपेण वर्णिता। केवलं प्रतिशतं 33 मिताः जनाः संक्रमिताः वर्तन्ते। डॉ हर्षवर्धनेन प्रोक्तं यत् संक्रमणकारणात् भारते मृत्युः परिमिति प्रतिशतं 1.8 मिता वर्तते। अखिलेऽपि जगति भारते मृत्युपरिमितिः न्यूनतमा वर्तते। प्रशासनेन प्रोक्तं यत् ऐषमः 280+ 800 लक्ष प्रहल परिमितेषु क्षेत्रेषु आषाढ़ीय सस्यानां वपनं विहितमस्ति। कृषि मन्त्रालयेन सूचितं यत् कोविड 19 महामार्यावधौ कृषकेभ्यः साहाय्य प्रदानार्थं प्रशासनेन नैके उपायाः विधीयन्ते। मन्त्रालयानुसारं 600+ 200 लक्ष प्रहलमित्रक्षेत्रेषु धान्यशस्यस्य वपनं विहितमस्ति। केन्द्रशासित प्रदेश जम्मू कश्मीरस्य प्रशासनेन केन्द्रप्रशासनद्वारा प्रायोजित कार्यक्रमाणां साक्षात् प्रवर्तनार्थं पञ्चायतेभ्यः अधिकारः प्रदत्तोऽस्ति। ग्रामीणव्यवस्थां सुदृढीकर्तुं प्रशासनेन पञ्चायतेभ्यः धनराशिः प्रदत्तोऽस्ति। अद्य ईद उल अजहा पर्व सोत्साहं समायोज्यते। ईद उल पर्वणः पूर्वसन्ध्यावसरे राष्ट्रपतिना उपराष्ट्रपतिना देशवासिभ्यः शुभकामनाः व्याहृताः। स्वीय सन्देशे राष्ट्रपतिना प्रोक्तं यत् पर्वेदं बलिदानस्य सौहार्द्रस्य प्रतीकत्वेन वर्तते इति वार्ताः।